नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं भासनाटकस्य चतुर्थभागस्य विषये आलोचनां करिष्यामः। एतस्य नाटकस्य चतुर्थभागस्य विषयस्य नाम भवति अभिमारकं भासः। तर्हि अयान्तु विषयारम्भं कुर्मः। अभिमारकम् एकं दृश्यकाव्यम् अथवा नाटकं भवति। अभिमारकं नाटकं भासः अरचयत्। अभिमारकनाटके षड् अंकाः सन्ति। अभिमारकनाटके प्रधानत्वेन अभिमारकुरङ्ग्योः प्रेमलीला वर्णिता अस्ति। अभिमारकः सौवीरराजधर्मस्य पुत्रः आसीत्। सौवीरराजधर्मः काश्यां राजा आसीत्। काशीयुवराजस्य सौवीरस्य पुत्र अयम् अभिमारकः भवति। कुरंगी कुन्तीभोजराजस्य अथवा कुन्तीभोजस्य कन्या अभूत्। अभिमारकम् इति नाटकस्य नायकः अभिमारकः भवति। अभिमारकम् इति रूपकस्य नायिका कुरंगी अभवत्। अभिमारक रूपके प्रधानः रसः शृंगाररसः अस्ति। अभिमारकम् इति नाटके प्रधाना रीतिः पाञ्चाली रीतिः भवति। अभिमारके नाटके प्रधानाः वृत्तिः कैशिकी वृत्तिः अस्ति। अभिमारके नाटके मुख्य गुणः माधुर्य गुणः वर्तते। अभिमारक नाटके प्रधान ध्वनिः रसध्वनिः विद्यते। अभिमारकं नाटकं महाभारतात् आगतम् अस्ति। अद्य एतावत् पर्यन्तं चतुर्थभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः पञ्चमभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।